श्रीपुनः चरणपद आपच पराददि मनसि न कन्यादेशु चेनुअडी रघुपुला तिलकनलीले याहाडी नालबगे बुद्धिहि ुद्धिबल कोडुतलिनीनुगि सुश्लेष विकारव जय हनुमान् ज्ञान गुणसागर जय कपीशमूलोकविभाकर रामबण्टनुपम बलवन्त

पीडितेः करदलितजवज्रगणनु भुजदलिधरिसी देवुपवीतवनु शङ्करजनन्य केसरिसूतने ते मूर्जगवन्द्यने चतुरनु सुगुणनु विद्यावन्तनु रामकार्यदलिदक्षनु इवनु रामकथामृतश्रवणासक्तनु सीतारामरमनदलिनलिवनु भरदी सञ्जीविनी तनु भरत समाननु नील नगेन्दु पोगळिद रामनु निन्ननु वन्दु भजिसलि सासिर पणिगळ नागनु निन्नय कीरुति रामनु तनक सनन्दरु नारद शेषरु निन्नय महिमेय हाडल शक्तरु होगळलशक्तरु कवि कोविदरु धर्म कुबेररु को दिक्पालकरु सुग्रीवगे उपकारवमाडिदे राममैत्रियनु कल्पिसि मेरेसिदे सा योजन दूरव फलवेन्दे स हिडि दन भि हिडितु प्रभुमुत्रिकेयनु जल दाटिरे अच्च मनले रुतिसिरे रामनराजेपली कावलि मिति हि हरुषी सुखसम्पदु हरिवी रक्षकी निरे भयवि लिगे वारभूतपिशाचि न शिशु दुरोगबलविध पीडे अनुदिनहनुमनस्मरणेयमाडे सङ्कटदि त्रिकरण अर्पिसि

साधु सन्तरिगे केशां शान्ति यधाम गलिसि दिगहुवर रामन प्रेमो कष्टसि दीनव निधिगलादाता आदनुजानकी कृपेन दीत रामरसवाय नृचि रामसेवे निनिन पगे रामनु सुलभ दुःखद सादर काल कुमिकालदली रामन मुन्दे पडवनमुन्दे हरिभक्तिविधया ल्लव ते वनु जय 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 हनुमान् गोसाई गुरुवररूप सकलदायिसिरे अनु दिरे तुलसीधासरमरयदिनिदिरे सुलभवो निवाल्मीकियकृपयो कचिचमु बेगणि कार्यदसिद्धियो सलिमनदलिहनुमनरूपा तणयलि क्रोधद्वेष नीगले नीगलित्रिक बेळगलि बेळगल सच्चिदानन्दद दा दीपल बेळगलि दीपल सच्चिदानन्ददीप दा दा पवन तनय हरण मङ्गल